नमो नमः। वेदः संसर्ग उभयं चेति वाच्य व्यवस्थितेः इति कारिकाम् अवलम्ब्य विचारः करणीयः वर्तते। तत्र भाष्यकारेण उक्तं सामर्थ्यं नाम भेदः संसर्गो वा उभौ वा आश्रियमाणो भेद संसर्गो वा सामर्थ्यम् इति। तत् एतस्मात् भाष्यात् आगच्छति यत् समासवाच्यत्वं भेदस्य संसर्गस्य उभयस्य च। तत्र समासवाच्यः भेदः, भेदशब्दः विशेषार्थकोऽपि भवतीति द्रव्यभेदानाः इत्यादौ। अतः अत्र भेदपदेन तादात्म्यसम्बन्धावच्छिन्न प्रतियोगितायाः अभावः अन्योन्याभावः क्रियते। तत्र समासवाच्यः भेदः इति उच्यमाने सति शङ्का भवति यत् अत्र राजप्रतियोगितः पुरुषानियोगितः उत पुरुषप्रतियोगितः राजविशिष्टपुरुषप्रतियोगितो वा राजानियोगितः भेदः वाच्यः इति। तत्र उच्यते अत्र एवं भूतः अत्र भेदः न वाच्यः यत् अपि तु राजपुरुषः इत्यस्मात् राजेतरसम्बन्धिभिन्नः पुरुषः इत्येवं रीत्या तत्र भेदः वाच्यः। यतोहि यदि तत्र मूलकारणे यदुक्तम् अराजकीयभिन्नः इति, यदि तादृशः बोधः स्वीक्रियते तर्हि पक्षमाणायाः आपत्तिः राजपुरुषो देवदत्तस्य, तस्याः निराकरणं न स्यात्। तत्र राजेतरसम्बन्धिभिन्नः पुरुषः यदा एवं बोधः स्वीक्रियते तदा राजपुरुषो देवदत्तस्य इयम् आपत्तिर्न भवति। इदं यतोहि राजपुरुषो देवदत्तस्य इत्यस्यायमर्थः तत्र राजसम्बन्धवति पुरुषे देवदत्तनिरूपितसम्बन्धस्य विवक्षायां राजपुरुषः देवदत्तस्य इति प्रयोगः भवति, इति प्रयोगः तत्र भवेत्। किं अत्र वृत्तस्य विशेषणयोगो न इत्यनेन तु बाधितुम् अशक्यं, यतोहि उपमितं व्याघ्रादिभिः सामान्याप्रयोगे इत्यत्र सामान्याप्रयोगे ग्रहणात् ज्ञापकात् वृत्तस्य विशेषणयोगो न इत्यत्र वृत्तपदेन समासघटकत्वे सति पदार्थान्तरनिष्ठविशेषतानिवृत्तप्रकारदाश्रयस्य ग्रहणं भवति। अतः अत्र पुरुषः तादृशः नास्ति, तस्मात् तत्र विशेषणयोगस्य सम्भवत्वात् राजपुरुषो देवदत्तस्य अस्य प्रयोगस्य आपत्तिः भवत्येव। अतः तद्वारणाय वेदस्य वाच्यत्वं स्वीकार्यं। यदा वेदस्य वाच्यत्वं स्वीक्रियते तदा राजेतर देवदत्त सम्बन्धिः पुरुषः इति बोधं प्रति राजेतर सम्बन्धिः भिन्नः इत्याकारिकाया बुद्धिः सा प्रतिबन्धिका वर्तते। अतः विरोधात् राजपुरुषो देवदत्तस्य अयं प्रयोगो न भवति। तथा च राजपुरुषः इत्यादि समुदायस्य पूर्व तत्र राजेतरस्य सम्बन्धिभिन्नः एवं प्रकारेण राजपुरुषः इत्यादि समुदायानां तत्र शक्तिः एतस्मिन् नृत्ये शक्तिः। तत्र अत्र पूर्वपदार्थस्य येन सम्बन्धेन उत्तरपदार्थे अन्वयः, तेन सम्बन्धेन पूर्वपदार्थेतरस्य उत्तरपदार्थे सम्बन्धित्वं भेदबुद्धिः प्रतिबध्नाति। तथा च राजपुरुषो देवदत्तस्य अयप्रयोगो न भवति। किन्तु यदा प्रीतिविषयत्वादिसम्बन्धेन देवदत्तस्य पुरुषे अन्वयविवक्षा तदा तु राजपुरुषो देवदत्तस्य अयप्रयोगः भवत्येव। यदि च तत्र कदापि राजपुरुषो देवदत्तस्य अयं प्रयोगः नेष्टः तर्हि समासार्थयो भेदः तत्र तत्प्रतियोगीभूतं यत् राजेतरसम्बन्धी इति तत्र सम्बन्धत्वेन सम्बन्धस्य निवेशः कार्यः। तथा च अयं प्रयोगो तत्र राजपुरुषः देवदत्तस्य अयं प्रयोगः न कदापि भविष्यति। तत्र उच्यते समासार्थः यः भेदः तत्र प्रतियोगितावच्छेदकं यत् राजेतरसम्बन्धिभिन्नत्वं राजेतरसम्बन्धित्वं तत्र प्रतियोगितावच्छेदके घटकतया प्रविष्टः यः सम्बन्धः तस्य पूर्वम् उपस्थितत्वात् तद्ज्ञानम् आवश्यकम्। अतः तत्र सम्बन्धः एव वाच्यः, समासवाच्यः सम्बन्धः एव स्वीकरणीयः इति। तत्र तथा च राजसम्बन्धवान् अयं बोधः भवति। तत्र यदि यथा तत्र उच्यते भिन्नकामनाभ्यः उभयस्यापि वाच्यत्वं, यदि च यथा भेदस्य अवाच्यत्वे राजपुरुषो देवदत्तस्य प्रयोगः तथैव सम्बन्धस्य अवाच्यत्वे
यत्किंचित् निरूपितं यत्किंचित् निरूपितं सम्बन्धाभावोति पुरुषे तत्र राजपुरुषाय प्रयोगः स्यात् यदा च वाच्यत्वं स्वीक्रियते यदा च संसर्गस्य वाच्यत्वं स्वीक्रियते तदा तु राजसम्बन्धवान् पुरुषः इत्याकारिकाया बुद्धिः सा यत्किञ्चित् निरूपित सम्बन्धाभावान् पुरुषः इत्याकारिकां बुद्धिं प्रति प्रतिबन्धिका वर्तते तस्मात् तत्र अस्माभिः पुरुषे राजपुरुषायं प्रयोगो न भवति एवञ्च राजेतरसम्बन्धि भिन्नः राजसम्बन्धवान्सायं पुरुषः अयमेव बोधः स्वीकरणीयः तत्र अनाजिकीय भिन्नः इत्ययं बोधः स्वीकरणीयः यतोहि तादृशे बोधे स्वीक्रियमाणे तु राजपुरुषोदेव तस्य आपत्तिः भविष्यत्येव तस्य निराकरणं कर्तुं न शक्यते वस्तुतस्तु भेदः वाच्यः इति न समीचीनं तथा हि यदि भेदस्य वाच्यत्वं स्वीक्रियते तर्हि भाष्ये अजास्वार्था वृत्तेः तत्र निरूपणं कृतं जास्वार्थायां वृत्तौ अवयवानाम् अनर्थत्वात् तत्र भेदस्य भेदे प्रतियोगिता निरूपकत्वसम्बन्धेन कस्यचित् तत्र अर्थस्यैव अभावात् न हि कस्यचित् अर्थस्य अन्वयः सम्भवति इति एवं संसर्गे अपि तत्र अन्वयः न सम्भवति तत्रापि तत्रापि प्रतियोगितानुरूपकत्वसम्बन्धेन न हि कस्यचित् तत्र अन्वयः सम्भवति इति कृत्वा तत्र भेदसंसर्गौ न वाच्यते अपि च युधिष्ठिरभार्या द्रौपदी इत्येव प्रयोगः इदानीं भेदस्य वाच्यत्वपक्षे राजपुरुषः इति समासेन कीदृशः बोधः जायते इत्यत्र कश्चन विवादः प्रदर्शितः भवतः ग्रन्थे अराजकीयभिन्नः पुरुषः इति ग्रन्थे प्रतिपादितं परन्तु तथा न वक्तव्यं राजेतर सम्बन्धि भिन्नः इति वक्तव्यमिति कुतः अराजकीयभिन्नः पुरुषः इत्युक्तौ इत्युक्तौ राजपुरुषः देवदत्तस्य इति प्रयोगः न वाजिते वा राजपुरुषः देवदत्तस्य इत्यस्य आपत्तिः तदवस्था एव स्यात् कथं तदवस्था यतोहि अराजकीयभिन्नः पुरुषः इत्यनेन अराजकीयभिन्नः इत्यस्य अर्थः राजसम्बन्धिभिन्नभिन्नः इति तथा च राजसम्बन्धिभिन्नभिन्नः इति तत्र अराजकीयभिन्नः इत्यस्य अर्थः तत्र राजसम्बन्धिभिन्नः इत्याकारिकां बुद्धिं प्रति तु राजसम्बन्धिभिन्नभिन्नः इत्याकारिका बुद्धिः प्रतिबन्धिका किन्तु राजेतरसम्बन्धिभिन्नः राजेतरसम्बन्धि इत्याकारिकां बुद्धिं प्रति अराजकीयपदस्य राजकीयपदस्य कोऽर्थः अराजकीयपदस्य कोऽर्थः परन्तः समीचीनं राजकीय इति पदस्य कथं निष्पत्तिः राज्ञः इदम् एवं किल राजकीयं न राजकीयम् अराजकीयं एवञ्च किं जातं राजसम्बन्धः आगच्छति राजकीयम् इत्युक्तौ राजसम्बन्धी चर्चः अराजकीयम् इत्युक्तौ तर्हि राजसम्बन्धिभिन्नभिन्नः इति इदानीम् अयं प्रयोगः न वाच्यते वा राजपुरुषः देवदत्तस्य इति अयं पुरुषः देवदत्तसम्बन्धी अपि देवदत्त राजसम्बन्धी अपि एवं देवदत्तसम्बन्धी अपि एवं किल अयम् अभिप्रायः अत्र इदानीं कुतो न वाच्यते अयं प्रयोगः राजकीयभिन्नः इत्यस्य बोधः राजसम्बन्धिभिन्नभिन्नः इति अराजकीयः अराजकीयभिन्नः इत्यस्य अर्थः राजसम्बन्धिभिन्नभिन्नः इति अराजकीयभिन्नः इत्यस्य तत्र अराजकीयभिन्नः इति यदा समासजन्यावधः स्वीक्रियते राजपुरुषः इत्यस्मात् तर्हि ये राजसम्बन्धिभिन्नभिन्नः इत्याकारिकाया बुद्धिः सा राजसम्बन्धिभिन्नः इत्याकारिकां बुद्धिं प्रति प्रतिबन्धिका न तु राजेतरदेवदत्तसम्बन्धि इत्याकारिकां बुद्धिं न सा बुद्धिः प्रतिबध्नाति तस्मात् तत्र राजपुरुषः देवदत्तस्य अयं प्रयोग अस्य प्रयोगस्य आपत्तिः तत्र आपत्तेः निराकरणं कर्तुं न शक्यते तस्मात् राजेतरसम्बन्धिभिन्नः अयमेव बोधः समासजन्यः स्वीकार्यः राजपुरुषः इत्येतत् समासजन्यमेव बोधः स्वीकार्यः ग्रन्थकाराणां कुत्र कर्तव्यम् अराजकीयभिन्नः देवदत्तः इति किल ग्रन्थकारैः उक्तं तर्हि कुत्र तात्पर्यं तैः अयं प्रयोगः बाध्यते इति ग्रन्थे उक्तं तर्हि
तात्पर्य अत्रैव स्वीक्रियते तदा तु नास्ति शतिः किन्तु तत्र लिखितं यत् समीचीनं तात्पर्यं तु अत्र एव समीचीनं।